गणेशाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। यम उवाच गणेश हेरम्ब गजाननेति महोहदर्स्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः। अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः। महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरैकदन्त वदन्तमेवं त्यजत प्रभीताः। प्रमोदमोदेति नरान्तकारे षडूर्मिहन्तर्गजकर्णढुण्ढे द्वे सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः। विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः। वैरिञ्चलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः। वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तबाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः। अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः। वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः। सिन्धोश्च शत्रो परशुप्रयाणे समीशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः। धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः। द्विधा चतुर्थी प्रियकश्यपाच्च धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः। यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः। गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः। विभो जगद्रूपगणेश भूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः। इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम्। भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात्। यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः
कुरुध्वं मा प्रवेशनम्। गणेशहेरम्ब गजाननेति महोहदर्शानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः। अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः। महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरैकदन्त वदन्तमेवं त्यजत प्रभीताः। प्रमोदमोदेति नरान्तकारे षडूर्मिहन्तर्गजकर्णढुण्ढे द्वे स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः। विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः। वैरिञ्चलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः। वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तवाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः। अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः। वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः। सिन्धोश्च शत्रो परशुप्रयाणे समेशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः। धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः। द्विधा चतुर्थी प्रियकश्यपाच्च धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः। यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः। गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः। विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः। इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम्। भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात्। यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनम्। गणेशहेरम्ब गजाननेति महोहदर्शानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ
प्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरैकदन्त वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे सडूर्मिहन्तर्गजकर्णढुण्ढे द्वे द्वारि सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्चलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तबाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रयाणे समीशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थी प्रियकश्यपाच धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनम् ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनम् गणेशहेरम्बगजाननेति महोहदर्शानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड
स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरेकदन्त वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे षडूर्मिहन्तर्गजकर्णढुण्ढे द्वे द्वारि सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्चलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तबाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रयाणे समीशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थी प्रियकश्यपाच धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनम् ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र संभीताः कुरुध्वं मा प्रवेशनम् गणेशहेरम्बगजाननेति महोहदर्स्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः
महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरेकदन्त वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे सडूर्मिहन्तर्गजकर्णढुण्ढे द्वे सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुगसर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्चलम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तवाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रयाणे समीशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थी प्रियकश्यपाच धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनं गणेशहेरम्बगजाननेति महोहदर्स्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरेकदन्त
वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे सडूर्मिहन्तर्गजकर्णढुण्ढे द्वे द्वारि सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः विनायकज्ञानविधातशत्रो पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुग सर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्च लम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तबाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रयाणे समेशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थी प्रियकश्यपाच धनप्रदज्ञानपदप्रकाशिन् चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनं ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनम् गणेशहेरम्बगजाननेति महोहदर्स्वानुभवप्रकाशिन् वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र वरेशपृथ्वीधरेकदन्त वदन्तमेवं त्यजत प्रभीताः प्रमोदमोदेति नरान्तकारे सडूर्मिहन्तर्गजकर्णढुण्ढे
द्वे सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः। विनायक ज्ञान विधात शत्रो पराशरस्यात्मज विष्णुपुत्र। अनादिपूज्या खुग सर्वपूज्य वदन्तमेवं त्यजत प्रभीताः। वैरिञ्च लम्बोदर धूम्रवर्ण मयूरपालेति मयूरवाहिन्। सुरासुरैः सेवित पादपद्म वदन्तमेवं त्यजत प्रभीताः। वरिन्महाखोध्वज शूर्पकर्ण शिवाज सिंहस्य अनन्तबाह। दितौज विघ्नेश्वर शेषनाभे वदन्तमेवं त्यजत प्रभीताः। अणोरणीयो महतो महीयो रवेर्जयोगेशज ज्येष्ठराज। निधीश मन्त्रेश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः। वरप्रदातर्दितेश्च शूनो परात्पर ज्ञानदतारवक्त्र। गुहाग्रज ब्रह्मपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः। सिन्धोश्च शत्रो परशुप्रयाणे समीशपुष्प प्रियविघ्नहारिन्। दूर्वाभरैरर्चित देवदेव वदन्त त्यजत प्रभीताः। धियः प्रदातश्च शमी प्रियेति सुसिद्धिदातश्च सुशान्तिदातः। अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः। द्विधा चतुर्थी प्रियकश्यपाच धनप्रद ज्ञानपदप्रकाशिन्। चिन्तामणि चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः। यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो। विधेः स्वानन्दज योगयोग वदन्तमेवं त्यजत प्रभीताः। गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम्। अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः। विभो जगद्रूपगणेश भूमन् पुष्टेः पतेयाखुगतेति बोधः। कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः। इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम्। भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनम्। ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात्। यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनम्। गणेशहेरम्ब गजाननेति महोहदर्शानुभवप्रकाशिन्। वरिष्ठसिद्धिप्रियबुद्धिनाथ वदन्तमेवं त्यजत प्रभीताः। अनेकविघ्नान्तकवक्रतुण्ड स्वसंज्ञवासिञ्च चतुर्भुजेति। कविसदेवान्तकनाशकारिन् वदन्तमेवं त्यजत प्रभीताः। महेशसूनो गजदैत्यशत्रो वरेण्यसूनो विकटत्रिनेत्र। वरेश पृथ्वीधरैकदन्त वदन्तमेवं त्यजत प्रभीताः। प्रमोदमोदेति नरान्तकारे षडूर्मिहन्तर्गजकर्णढुण्ढे। द्वे सिन्धो स्थिरभावकारिन् वदन्तमेवं त्यजत प्रभीताः। विनायक ज्ञान विधात शत्रो
पराशरस्यात्मज विष्णुपुत्र अनादिपूज्याखुग सर्वपूज्य वदन्तमेवं त्यजत प्रभीताः वैरिञ्च लम्बोदरधूम्रवर्ण मयूरपालेति मयूरवाहिन् सुरासुरैः सेवितपादपद्म वदन्तमेवं त्यजत प्रभीताः वरिन्महाखोध्वजशूर्पकर्ण शिवाजसिंहस्य अनन्तवाह दितौजविघ्नेश्वरशेषनाभे वदन्तमेवं त्यजत प्रभीताः अणोरणीयो महतो महीयो रवेर्जयोगेशज्येष्ठराज निधीशमन्त्रीश च शेषपुत्र वदन्तमेवं त्यजत प्रभीताः वरप्रदातर्दितेश्च शूनो परात्परज्ञानदतारवक्त्र गुहाग्रज ब्रह्मपपार्श्वपुत्र वदन्तमेवं त्यजत प्रभीताः सिन्धोश्च शत्रो परशुप्रयाणे समेशपुष्पप्रियविघ्नहारिन् दूर्वाभरैरर्चितदेवदेव वदन्त त्यजत प्रभीताः धियः प्रदातश्च शमीप्रियेति सुसिद्धिदातश्च सुशान्तिदातः अमेयमायामितविक्रमेति वदन्तमेवं त्यजत प्रभीताः द्विधा चतुर्थीप्रियकश्यपाच्च धनप्रदज्ञानपदप्रकाशिन् चिन्तामणे चित्तविहारकारिन् वदन्तमेवं त्यजत प्रभीताः यमस्य शत्रो ह्यभिमानशत्रो विधेर्जहन्तः कपिलस्य सूनो विधेः स्वानन्दजयोगयोग वदन्तमेवं त्यजत प्रभीताः गणस्य शत्रो कपिलस्य शत्रो समस्तभावज्ञ च भालचन्द्रम् अनादिमध्यान्तमयप्रचारिन् वदन्तमेवं त्यजत प्रभीताः विभो जगद्रूपगणेशभूमन् पुष्टेः पतेयाखुगतेति बोधः कर्तुश्च पातुश्च तु संहरेति वदन्तमेवं त्यजत प्रभीताः इदमष्टोत्तरशतं नाम्नां तस्य पठन्ति ये शृण्वन्ति ते सुवैभीताः कुरुध्वं मा प्रवेशनम् भुक्तिमुक्तिप्रदं ढुण्ढेर्धनधान्यप्रवर्धनम् ब्रह्मभूतकरं स्तोत्रं जपन्तं नित्यमादरात् यत्र कुत्र गणेशस्य चिह्नयुक्तानि वै भटाः धामानि तत्र सम्भीताः कुरुध्वं मा प्रवेशनम्।